ఓం శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాం ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్ నూతిభిస్సేదసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతి ధీనామవిత్రయవతు. గణేశాయ నమః, సరస్వత్యై నమః, శ్రీ గురుభ్యో నమః. హరి ఓం నమో భగవతే రుద్రాయ. ఓం నమస్తే రుద్రమన్యవ ఉతోతైషవే నమః. నమస్తే అస్తు ధన్వనే బాహుభ్యాముదతే నమః. యా తైషు శివతమా శివం బభూవతే ధనుః. శివా శరవ్యా యాతవతయా నో రుద్రమృళయ. యాతే రుద్ర శివా తనూరఘోరా పాపకాశినీ. తయా నస్తనువాసంతమయా గిరిశంతాభిచాకషీ. యామిషుం గిరిశంతహస్తే బిభర్స్యస్తవే. శివాంగిరిధ్రతాం కుర్మాహి గుంసీః పురుషం జగద్. శివేణ వచసా త్వా గిరిసాచ్చా వదామసి. యథా నత్సర్వమిజ్జగదయక్వగుం సుమనా అసద్. అద్యవోచదధివక్తా ప్రథమౌ దేవ్యోభిషగ్. అహీగుష్ట సర్వా ఆంజంభయన్ సర్వా ఆశ్చయాతు ధాన్యః. అసౌ యస్తామ్రో అరుణ ఉత బభ్రుస్తు మంగళః. ये क्षेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रसो वै शागुं हेड ईमहे. असुव्यो वसर्पथि नीलग्रीभो विलोहितः. उतैनं गोपा अदृशन्नदृशन्नुदहार्यः. उतैनं विश्वा भूतानि दृष्टो मृडयातिनः. नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेडुजे. अतो ये अस्य सत्त्वानोऽहं देभ्यो करन्नमः. रमुञ्चन्मनस्तम्भयोराग्नियोर्जाम् यास्तदेहस्तैषवः पराता भगवोप. अवदत्य समस्वगुं सहस्राक्षसुते निवेदि कल्याणान्मुखाशिपूर्णः सुमना भव. यज्जन्दलर्कभर्तिनो विशल्यो बाणवागुम् उत अनेकन्नस्तेषु आभुरस्य निसङ्गतिः. याते हेतिर्मे दृष्टवहस्ते बभूवते ननो. तयास्मान् विश्वहस्वमयक्मया परिभुजा. नमस्ते अस्त्वायुधायानाथाय दृष्टवे. उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने. परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः. अतो ये दुष्टभारे अस्मन्यते हितम्. शम्भवे नमः. नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. ॐ हर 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 हर. नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः कीर्त्याय च कूल्याय च नमः भार्याय च भार्याय च नमः प्रकरणाय चोत्तरणाय च नमः हार्याय च लाभ्याय च नमः षष्ट्याय च वेन्याय च नमः विभक्त्याय च प्रवाच्याय च. ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्. उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्. ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्. उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्. ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्. उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्.
चक्षुश्च मे मयश्च मे भ्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यदश्च मे भगश्च मे द्रविणं च मे धत्ता च मे श्रेयमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसूश्च मे श्रीरं च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे जीवादश्च मे दीर्घायुध्वं च मे नमित्रं च मे वयं च मे सुगं च मे शयनं च मे सूषा च मे सुदिनं च मे न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानसो हरेण नाकं निहितं गुहायां विप्राददेव यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोगाद्यतयः शुद्धतत्त्वा ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे प्रखरं विभावं परमेश्वबोधं यत्पुण्डरीकं पुरमध्यसग्रस्तम् तत्रापि दह्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः एधा देवी दुषमाणानाघात् विश्वासी भद्रा सुमनस्य माना तया दुष्टानुदमाना दुरुक्तान् बृहत्वदेव विदते सुवीराः तया जुष्टऋषुर्भवति देवित्वया ब्रह्मागतश्रीहृदत्वया तया जुष्टश्चित्रं विन्दते वसुसानो जुषद्भद्रविणो न मेदे मेधां महीन्द्रो ददातु मेधां देवे सरस्वती मेधां मे अश्विना भुवावा दत्तां पुष्करस्रजाम् अप्सरासु जया मेधा गन्धर्वेषु शयन्मनः दैवी मेधा सरस्वती सा मां मेधा सुरभिर्जुषुता स्वाहा आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्याम् मेधा सुप्रतीकाजुषन्ताम् मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो प्राजो ददातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति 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 श्रीगुरुभ्यो नमः हरिः जय जय गजानन गणनाथ जय जय गजानन गणनाथ गजानन गणनाथ गौरी नंदन गणनाथ गौरी नंदन गणनाथ गौरी
मुरली
शंकर भोलेनाथ शंकर साईनाथ शिव शंकर भोलेनाथ शिरडी पुरी समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय।